अस्तु इदानीं स्वागतं सर्वेषाम्। अद्य भारती पूजा अवसरे ये आगतवन्तः पूजायां तेषां सर्वेषां कृते सादरं स्वागतम्। इदानीं प्रथम कार्यक्रमम् आरम्भं कुर्मः। प्रथमम् अस्ति श्राव्या भगिनी दीपज्वालनं कृत्वा प्रार्थनाश्लोकान् अपि वदतु कृपया। नमस्ते, मम नाम श्राव्या। शुक्लां भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा। ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तौ वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्षणनुकुर्याम विश्वं शान्तिसमन्वितम्। सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांतिः। हरिः ओम। अस्तु, धन्यवादः भगिनी। अग्रे पवित्रा भगिनीं प्रार्थना करिष्यामि। भगिनी शिबिरगीतं गायतु। अस्तु महोदय। वन्दे भारत मातरं वद भारत वन्दे मातरं वन्दे मातरं वन्दे मातरं वन्दे मातरम्। जन्मभूरियन्वीरवराणां त्यागधनानां वीराणां मातृभूमये लोकहिताय च नित्यसमर्पितचित्तानां जितकोपानां कृतकृत्यानां वित्तं तृणवद धृष्टवतां मातृसेवनादात्मजीवने सार्थकतामानीतवतां। वन्दे भारत मातरं वद भारत वन्दे मातरं वन्दे मातरं वन्दे मातरं वन्दे मातरम्। ग्रामे ग्रामे कर्मदेशिकास्तत्त्ववेदिनो धर्मरताः अर्थसञ्चयत्यागहेतुको धर्मसम्मत काम इह नशवरबुद्धिः क्षणपरिवर्तिनि काये आत्मन्याधरधीः जातो यत्र हि स्वस्य जन्मना धन्यं मन्यत आत्मानं। वन्दे भारत मातरं वद भारत वन्दे मातरं वन्दे मातरं वन्दे मातरं वन्दे मातरम्। मातस्त्वत्तो वित्तं चित्तं स्वत्वं प्रतिभादेह बलं नाहं कर्ता कारयसि त्वं
निःस्पृहता मम कर्मफले अर्पितमेत जीवनपुष्पम् अर्पितमेत जीवनपुष्पं मातस्तव शुभपादतले नान्यो मन्त्रो नान्यचिन्तनं नान्यद्देशहिताभिहुति वन्दे भारतमातरं वद भारत वन्दे मातरं वन्दे मातरं वन्दे मातरं वन्दे मातरम्। धन्यवादः भगिनी, उत्तमं मधुरं गीतं। धन्यवादः। अनन्तरम् अहं विष्णुमहोदयं पञ्चाङ्गपठनार्थम् आह्वयामि। महोदय। अस्मि महोदय, अस्मि, अत्र अस्मि। अस्मद्गुरुभ्यो नमः, सर्वेभ्यो नमस्कारः। शुभे शोभने मुहूर्ते आद्य ब्रह्मणः द्वितीय परार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमे पादे क्रौञ्चद्वीपे अस्मिन् वर्तमाने व्यवहारिके 1553 कलिवर्षे चान्द्रमानेन 6 संवत्सराणां मध्ये श्रीमत्प्लवनाम संवत्सरस्य उत्तरायणे शशिरऋतौ माघमासे शुक्लपक्षे 12 आर्द्र नक्षत्रे प्रीतियोगे बलवकर्णाम् अद्य शनिवासरः। अस्तु महोदय। अस्तु, धन्यवादः महोदय। इदानीम् अहं, भवन्तः सर्वे जानन्ति एव, अहं फ्रिस्को केन्द्रं 1 अस्मिन् केन्द्रस्य संयोजकः। नमः सर्वेभ्यः। अद्य अस्माकं कृते शुभदिनं। किमित्युक्ते वयं सर्वे मिलित्वा विशेषरूपेण भारतीपूजोत्सवम् आचरामः। भारतीपूजायां भवतां हार्दं स्वागतम्। सभायाम् उपस्थिता मुख्यातिथि डालस् राज्यसंयोजिका, एतत् एव न, अन्य 3 राज्यान् अपि सा नेतृत्वं करोति। महाभागा सरस्वती महोदयं सादरं स्वागतं करिष्यामि सभायाम्। अनन्तरं सभायाम् उपस्थिताः डालस् केन्द्राणां संयोजकानां, शिक्षकानां, कार्यकर्तॄणां कृते अपि हार्दं स्वागतं प्रकटयामि। मुख्यविषयः एतदस्ति, वयं भारतीपूजां प्रतिवर्षं भक्त्या करिष्यामः, परन्तु पूजां किं करणीयम् अस्माभिः, तस्याः वैशिष्ट्यं किम् उद्दिश्य एतत् पूजा, एतान् विषयान् सरस्वती महोदयम् अस्मान् बोधयतु इति प्रार्थनां करोमि। महोदय, कृपया अस्मान् बोधयतु। धन्यवादः। धन्यवादः रवि महोदय। यथाशक्यं निश्चयेन करिष्यामि। सर्वेषां नमस्कारः। अहं सरस्वती अस्मि। अद्य तु शुभं दिनम् अस्ति, भारती पूजा इति, अतः एव वयं सर्वे सम्मिलिताः। इदानीं भारती इत्युक्ते किं, कोऽपि जानन्ति वा? भारती अनन्तरं पूजा, पदद्वयं स्तः तत्र। सहायं करोतु। रवि महोदय उक्तवान् भवती वदतु इति, इदानीम् अहं सहायं पृच्छामि। भारती इत्युक्ते इण्डिया। उत्तमं, भारतम् एकं, भारतम् इति राज्यं खलु।
आम् अनन्तरं किमपि अस्ति वा इतोपि? सरस्वती सरस्वती देवी देवी भारती देवी तस्याः अपरनाम सरस्वती या देव्याः भारती इति। अपरम् अनन्तरम् इतोपि कोऽपि चिन्तयितुं शक्यते वा? अहं किञ्चित् इव किं क्लू ददामि। भवन्तः सर्वे किं पठन्ति? संस्कृतं संस्कृतं संस्कृतभाषा अपि भारती इति एव। अतः भारती पूजा इत्युक्ते भारती वदतु। भारतदेशस्य राज्यस्य पूजा, अनन्तरं भारती देव्याः पूजा, अनन्तरं भाषायाः पूजा। एतत् एवम् अत्र त्रयमस्ति खलु, त्रयाणामपि पूजा प्रचलति अद्य। इदानीम् अस्माकं श्राव्या भगिनी दीपज्वालनं कृतवती। वयं सर्वे अपि हस्तः आनीय योजयित्वा प्रार्थनां कृतवन्तः। भारती देव्याः प्रार्थनाम् अभवत् खलु। तदा यथा सा तत्र दीपज्वालनं कृतवती, किम् अभवत् तत्र? किम् अभवत्? दीपज्वालनं, दीपः अस्ति तत्र, कः अस्ति, ज्वालनं कृतवती, किम् अभवत् तत्र? अन्धकारः आसीत् वा? रात्रिकालः इव कृष्णवर्णीयः आसीत् वा? सर्वत्र अन्धकारः, नो चेत् सूर्यस्य इव किम् आसीत्? प्रकाशः खलु। प्रकाशः, प्रकाशः इत्युक्ते ब्रैट्नेस्। तत् तत् भारतं, भारतम् इति अस्ति चेत् भासि भासी रति इति भारतम् अस्तु वा? भासी रति इति भारतम्। अतः इदानीं भासी इत्युक्ते किं? प्रकाशः, प्रकाशः। प्रकाशः इत्युक्ते किम्? इदानीं वयं संस्कृतवर्गं भाषा संस्कृतभाषा पठितुम् आगतवन्तः। इदानीं प्रकाशः इत्युक्ते किं? कः सम्बन्धः? ज्ञानम् इति। कुत्र ज्ञानम्? इदानीम् अस्माकम् अन्धकारः यत् अस्ति, अज्ञानं यत् अस्ति, तत् तत्र प्रकाशः आगच्छति। दीपज्वालनेन वयं प्रार्थनां कुर्मः। विद्या ददातु, ज्ञानं ददातु इति प्रार्थनां कुर्मः खलु। तद् भासि रति, रति इत्युक्ते इच्छा खलु, इच्छा। किं रति? किम् इच्छति भवान्? किम् इच्छति? ज्ञानम् इच्छामि, भवान् ज्ञानम् इच्छति। अतः प्रकाशः इत्युक्ते अस्माकं ज्ञानम्, ज्ञानम् इच्छामि। अतः भारतम् इति पदस्य ज्ञानं, कः ज्ञानम् इच्छति? ज्ञानं कः इच्छति? वयं सर्वे इच्छामः ज्ञानं खलु। वयं सर्वे ज्ञानम्, अतः एव भारतीयाः भारतीयाः सर्वे ज्ञानम् इच्छन्ति इति। वयं सर्वे बुद्धिमान् खलु। वयं सर्वे ज्ञानम् इच्छामः, संस्कृतम् इच्छामः। अनन्तरं संस्कृति, संस्कृत्याः पूजा कर्तुम्
इच्छामः। संस्कृत्याः पूजा इत्युक्ते किं? संस्कृति, कल्चर कल्चर्, उत्तमं। तदा संस्कृति। इदानीं पूजावेलायां वयं सर्वे हस्तौ योजयित्वा नेत्रमपि निमील्य उपविश्य वयं रटनं कृतवन्तः। अस्माकं ज्येष्ठान् आदरः दद्मः। एतत् सर्वम् अस्माकं संस्कृतभाषा पठामः। एतत् सर्वे अपि संस्कृति अस्ति खलु। अतः भारती पूजा इत्युक्ते पूजा अत्र त्रयं भवति। के? भारत्याः पूजा, भारतस्य पूजा, संस्कृतभाषायाः पूजा। अतः अद्यतनदिनः बहु बहु विशेषः अस्ति। कारणं किमर्थं? पार्टी पूजानां भारती पूजायां वयं सर्वे उपस्थिताः। भारती पूजा इत्युक्ते त्रयमपि वयम् अर्थः त्रयम् अस्ति। त्रयाणामपि पूजां कर्तुं वयं सर्वे अत्र आगतवन्तः। पूर्वं तु भारती देवी, सरस्वती देव्याः, भारतमातायाः तत्र चित्रं भवति स्म। अनन्तरं वयं सर्वे तत्र गत्वा पुष्पं वा दीपज्वालनं कुर्मः, पुष्प अर्पणं कुर्मः। अनन्तरं यत्किमपि वयम् इदानीम् अहं शिक्षिका अस्मि, यत्किमपि अहं जानामि तत् भारतम् इति विषये किञ्चित् किञ्चित् अहम् उक्तवती। तादृशमेव भवान् इदानीं सङ्गीतकारः अस्ति चेत् भवान् सम्यक् गातुं शक्यते चेत् इदानीं पवित्रा भगिनी सम्यक् उत्तमरीत्या गीतवती। तस्याः अर्पणं कृतवती। इदानीं शिक्षकाः सर्वे अपि भवन्तः कृते बहूनि विशेष अस्माकं भारतीय ज्येष्ठाः तेषां चारित्रविषयान् तत्र अर्पयन्ति। अस्माकं ज्ञानार्थं ते अर्पयन्ति। तत् अर्पणं। नो चेत् कार्यं कुर्मः। शिक्षिका अस्मि, सर्वं वी आर् आल् वालण्टियर्स्, ऐच्छिकारः खलु, कार्यकर्तारः। वयं सर्वे अर्पणं कुर्मः। अस्मिन् दिने यत्किमपि अस्माकं शक्त्या अस्ति कर्तुं शक्यते, तस्यापि अर्पणं भविष्यति। एवं भारती पूजा वेलायाम् एवं भविष्यति। गीतं गायामः, अनन्तरम् अन्तिमे प्रसादमपि स्वीकुर्मः। परन्तु रवि महोदयम् अहं प्रार्थयामि, अग्रिमे वर्षे तत्र माण्टेसरी वा तत्र गत्वा संस्कृतं पठामः, एतादृश भारती पूजा भविष्यति, तस्मिन् समये अस्माकं प्रसादमपि स्वीकुर्मः, डबल डोस्। एवम् अस्तु महोदय। एवमेव भवतु। एतदेव अस्मिन् दिनस्य भारती पूजायाः वैशिष्ट्यं। किमर्थं भारतम् इत्युक्ते किं? राज्यस्य भाषायाः अस्माकं संस्कृति भारती देव्याः पूजा भविष्यति अत्र अस्मिन् दिने। अतः महान् सन्तोषः। इदानीं तत्र शिक्षकाः, अनन्तरं मातापितरः, भवन्तः सर्वे माम् आहूय किञ्चित् वदतु इति उक्तवन्तः। यत्किमपि अहं जानामि किञ्चित् अहमपि बहु सन्तोषेण आनन्देन सर्व भवतः पुरतः स्थापितवती। इदानीम् इतोपि अग्रे अग्रे भवन्तः पठन्तु शिक्षकाः। इदानीं कार्यक्रमाः प्रति गच्छामः। भारती पूजा अवसरे सर्वेषां कृते शुभाशयाः। मङ्गलं भवतु। जयतु संस्कृतम्। अस्तु, धन्यवादः महोदय। उत्तमरीत्या बोधितवती भवती। अहमपि न ज्ञातवान् एतत् अस्ति इति। बहवः धन्यवादः। अग्रिमे वयं सरामः। महोदय, आदित्य महोदय अस्मिन् मास माघमासं सूर्यभगवानस्य प्रीतिमासम् इति उच्यन्ते। तदर्थमेव वयम् आदित्यहृदयं
पठामः मिलित्वा। आदित्य महोदय आम् सिद्धः अस्ति वा भवान्? आम् अस्तु। नमस्कारः। ततो ह्युद्धः परिश्रान्तं समरे चिन्तया स्थितं रावणं जागृतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य दृष्टमभ्यगतो रणम् उपागम्य ब्रवीद् रामम् अगस्त्यो भगवान् ऋषिः राम राम महाभावो शृणु गुह्यं सनातनम् येन सर्वा नरीन् वत्सा समरे विजयिष्यसि आदित्यदं पुण्यं सर्वशत्रुविनाशनम् ज्यावहं जपे नित्यम् अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेषः तेजस्वी रश्मिभावनः एष देवसुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दप्रजापतिः महेन्द्रो दनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साद्य ह्यश्विनो मारुतो मनुः वायुर्वन्नि प्रजा प्राणा ऋतुकर्ता प्रभाकरा आदित्यः सविता सूर्य खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः हिरण्यरेता दिवाकरः हरिदश्व सहस्रार्चिर्सप्तसप्तैर्मरीचिमान् तिमिरोन्मतनः शम्भुष्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्र शङ्कः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्गजः सामपारगः घनवृष्टिर्वां मित्रो विन्ध्यवीती प्लवङ्गमः आतपी मंडली मृत्युः पिंगलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्र ग्रह ताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यश्चाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशनाशुशेषाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोज्ञाय हिमज्ञाय शत्रुज्ञाय मितात्मने कृतघ्नज्ञाय देवाय ज्योतिषां पतये नमः तप्तचामेर्हराभाय वह्नये विश्वकर्मणे नमोस्तमोभिनिघ्नाय रवे लोकसाक्षिणे नाशयत्येष वैभूतं तथैव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष स्तुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च कृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघवः पूजयस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजेष्यसि अस्मिन् क्षणे महाभावो रावणं त्वं वजिष्यसि एवमुक्ता तदा गस्त्यो जगाम च यथागतम् एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामासु सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् विराचम्या शुचिर्भूत्वा धनुराधार्य वीर्यवान् रावणं प्रेक्ष्य हृष्टात्म युद्धाय समुपागमत् सर्वयत्नेन महता वदे तस्य धृतोऽभवत् अत रवदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहर्षमाणः निशिचरपति संशयं विदित्वा सुरगणं मध्यगतो वाचस्वरेति। धन्यवाद। नमस्ते, धन्यवादः महोदय। इदानीं तु श्रवणानन्तरं वयं
सांस्कृतिककार्यक्रमाः सन्ति, कल्चरल् प्रोग्राम्स् इव कथ्यन्ते खलु तद्. So we will start that, and I request Mahodaya, Raghuraman Mahodaya, Bhavan Siddhan asti va? We did today being the Bharati Puja, यथा सरस्वती महोदया उक्तवती, भारतस्य महान् पुरुषाणां जीवितकथां नीत्वा वयं एकं चित्रमुद्रणं, वयम् इत्युक्ते शिक्षकाः जनाः चित्रमुद्रणं कृतवन्तः, तद् प्रदर्शयामः, आगच्छन्तु पश्यामः. आङ्ग्लभाषायामपि वदति वा महोदय? एकवारम् आङ्ग्लभाषायामपि किञ्चित्. Yeah, today being Bharati Puja, and as our Samyojika Saraswati Mahodaya has indicated that it is like you pray to Saraswati Mata, you pray to language, you pray to your motherland, Bharatam. So Bharatam, it's like any country is made of great people, right? So India is so great because of the people who took birth there and then did human service to the nation. So to commemorate all their sacrifices, and again this year is our 75th Indian independence year. So we got 1947 independence from British. So this is the 75th year. So Samskrita Bharati all across the world, so to say, is running a program called Amrita Abhiyanam. So what that program is, we are celebrating our great leaders, poets, cultural leaders, spiritual leaders, whoever they may be, poets, everyone, and our freedom fighters, including until the recent independence and after that too. So we teachers, to be a little different from every time, the cultural program is actually is composed of a video presentation done by all the teachers. So bringing you the great the life stories of great people from India. So let's all come and watch what is presented to us and learn from it. Okay, Mahodaya, you may start. So are you able to see the screen? Yeah. भारती पूजायां सर्वेषां स्वागतम्। अत्र स्वीकृतविषयः महापुरुषाः इति। वयं लोकस्य चरित्रं यदि पठामः, प्रत्येकस्य देशस्य अपि महदेकं चरित्रं भवति एव। ते तु प्रायः अन्य भारतं विहाय अन्यदेशं यदि स्वीकुर्मः, तत्र तेषां चरित्रं पश्यामः। तेषां चरित्रम् इत्युक्ते प्रत्येकदेशस्य इति स्वीकुर्मः चेत् एकस्मिन् पुस्तकपरिमितं मात्रं स्यात्। केचन देशाः भवन्ति, विशेषतया चीनदेशः इत्युक्ते प्रायः पुस्तकद्वयं पुस्तकत्रयम् इत्यादि परिमितं भवति। तावदेव वयं स्वयं चिन्तयामः, विषयः कः, चिन्तनीयविषयः अत्र किञ्चिदस्ति। यदि भारतस्य सम्पूर्णं चरित्रम् एकेन ग्रहीतव्यं चेत् कति वर्षाणि, पुस्तकं त्यजामः, कति वर्षाणि उत कति जन्मानि अपेक्षितानि इति। भारतस्य चरित्रं तावत् बृहदस्ति, तावत् बृहदस्ति। जन्म जन्मान्तरे अपि पठितुं न शक्नुमः। प्रत्येक कोणे महापुरुषाः भवन्ति, तावन्तः सन्ति अत्र। चरित्रं स्वयं कल्पितं न भवति किल। चरित्रं न स्वयं उद्भवति, कुतश्चित् आकाशात् अकस्मात् न उद्भवति। चरित्रं निर्मातव्यं,
चरित्रं नाम किं? घटनाः भवन्ति एकस्य जीवने वा कदाचित् समये कस्मिंश्चित् समये घटनाः भवन्ति, तेषां सङ्ग्रहणं नाम चरित्रं। चरित्रं नाम पठनीय अंशः, अनुष्ठातव्य अंशः, ततः एकः पाठः अस्ति चरित्रतः, तदेव चरित्रमिति भवति। अल्पं वा भवतु महद् वा भवतु तत् चरित्रं। चरित्रं महापुरुषैः एवं निर्मितं भवति। भारतचरित्रे एव बालादारभ्य वृद्धपर्यन्तं, सामान्यादारभ्य सन्यासिपर्यन्तम् अन्तर्भूताः भवन्ति। प्रत्येके चरित्रे न केवलं साहसं, सर्वत्र अन्यत्र पश्यामः चेत् चरित्रं नाम साहसांशः, परन्तु भारते त्यागांशः द्रष्टुं शक्नुमः, त्यागांशान् द्रष्टुं शक्नुमः। तदेव तदन्यद् अस्ति भारतस्य वैशिष्ट्यं। प्रत्येकचरित्रे एवं मिश्रितं भवति त्यागः इति। अन्यत् सर्वं पश्यामः चेत् भोगदेशः इति वदामः, भारतमेव त्यागदेशः। एवं स्वामी विवेकानन्दः यदा तेषां देशान्तरं सर्वं गतवन्तः, भारतात् गत्वा परिक्रमणं कृत्वा पुनः यदि भारतं प्राप्तवन्तः, तदा कन्याकुमारी तत्र एव अवतीर्णः। ते अवतीर्य ते किं कृतवन्तः इति, भूमौ पतित्वा तत्र विद्यमान बीच् आसीत्, तत्र विद्यमान मृत् तेषां शरीरे लेपितवन्तः। केनचित् एवं पृष्टं, स्वामीजी भवतः किम् अभवत्, उन्मत्तः जातः वा भवान् अन्यदेशं गत्वा इति। तदा विवेकानन्देन उक्तं, न अहं भोगदेशात् आगच्छामि, अयमेव त्यागदेशः, अस्य मृद् लेपनेन मम पवित्रता भवति इति। तादृशदेशः अस्ति भारतदेशः। अत्र पश्यामः नचिकेतः इति लघुबालकः, तस्य त्यागभावना, यमधर्मराजं दृष्टवान् किल, यमराजं द्रष्टुं तस्य धैर्यमासीत्, तत्र त्यागभावना आसीत् अपि आसीत्। पन्ना इति एका छात्री नाम सेविका, सा स्वस्य पुत्रं बलिदानं कृतवती मेवाड़ राज्यस्य राजकुमारस्य, समानवयस्कः लघुबालकः राजकुमारः, तस्य रक्षणाय स्वपुत्रस्य बलिदानं दत्तवती। सुमित्रा स्वपुत्रं लक्ष्मणं सन्तोषेण गच्छतात यथा सुखम् इति रामसेवार्थं प्रेषितवती। एकः वृद्धः स्वस्य जीवनम् अर्पितवान्, नलन्दातः पुस्तकानाम् आनयनं बहिर्नयनं यदा ते ज्वालनं कृतवन्तः किल नलन्दायाः, दे सेट इट टू फायर, तद् रक्षणाय एकः वृद्धः बलिदानं दत्त्वा स्वजीवनम्। एवं भूयिष्ठं प्रत्येककोणे भारतस्य प्रत्येकक्षणे एकः महापुरुषः जन्म प्राप्तवान् इति वदामः चेत् तद् अधिकः विषयः न भवति एव। भारते एव सर्वत्र महापुरुषाः भूयिष्ठाः भवन्ति एव। अत्र एव ग्रामे ग्रामे सिद्धवनमस्ति, अत एव खलु मृदपि च चन्दनम् अस्मिन् देशे इति वदन्ति। महान् सन्तोषविषयः अद्य भारतीपूजा सन्दर्भे महापुरुषाणां परिचयः इति अनेके अस्माकमेव संस्कृतभारती जनाः अनेकानां महापुरुषाणां विषये किञ्चित् मात्रेण वदन्ति। तत् श्रुत्वा ततः एकांशं वा स्वीकृत्य तज्जीवने यदि वयम् अनुष्ठानपर्यन्तम् आनयामः तद्वरं भवति। धन्यवादः। नमस्कारः। अहं भारतमाता अस्मि। मम संस्कृति प्राचीना अतिपुरातना च अस्ति। एषा भारतभूमिः समृद्धा सम्पदयुक्ता च आसीत्।
अनेके श्वेतजातीयाः यवनाः एतया आकृष्टाः अभवन्। ते प्रथमं वणिजः भूत्वा अत्र आगत्य नयवञ्चकाः सन्तः देशस्य दुराक्रमणं कृतवन्तः। तेभ्यः आक्रमकेभ्यः देशस्वातन्त्र्यं प्राप्तुं बहवः देशभक्ताः धीराः वीराः सङ्ग्रामं कृतवन्तः। केचन जनाः अहिंसामार्गम् अनुसृतवन्तः। केचन देशभक्ताः लेखनेन देशवासिषु देशभक्तिं जागरितवन्तः। एतान् विभिन्नान् मार्गान् अनुसरन्तः स्वातन्त्र्यवीराः सर्वे देशरक्षणाय सनातनधर्मरक्षणाय च अहर्निशं विना भीतिं कठोरपरिश्रमं कृतवन्तः। एते सर्वे मम वीरपुत्राः इति सगर्वं सानन्दं घोषयामि। अद्य वयं केचन विख्यातवीराणाम् अपि च अश्रुतवीराणां जीवितकथाः जानाम, शृण्वाम, पश्याम। नमस्कारः। श्रीगुरुभ्यो नमः। सभाभ्यः सभापतिभ्यश्च वो नमः। श्रीशङ्करभगवत्पादः भारते केरलाराष्ट्रे कालडीग्रामे 8मे शताब्दे अजायत्। तस्य पिता शिवगुरुः, माता आर्याम्बिका। 5मे वर्षे शङ्करस्य उपनयनं कृतवान्। 8मे वर्षे चतुर्वेदान् विदितवान्। तदनन्तरं शङ्करः गुरुम् अवीक्ष्य अगच्छत्। नर्मदानद्याः तीरे श्रीगोविन्दभगवत्पादम् अपश्यत्। गुरुः तं दिव्यं बालकं शङ्करं दृष्ट्वा शिष्यरूपेण सम्पादितवान्। तदनन्तरं वाराणसीं गत्वा विद्वज्जनैः ज्ञानसिद्ध्यर्थम् अगच्छन्। श्रीभगवत्पादः व्यासेन कृतं ब्रह्मसूत्रस्य उपनिषदः तथा गीताभाष्यं रचितवान्। तयोः प्रस्थानत्रयभाष्यम् इति प्रसिद्धः। अनेकस्तोत्राणि काव्यानि च अरचयन्। तेषु भजगोविन्दं, सौन्दर्यलहरी, शिवानन्दलहरी, विवेकचूडामणि, करावलम्बस्तोत्रं च अनेकानि बहवः सन्ति। सः भारतस्य सर्वासु दिक्षु पर्यटनं कृत्वा अद्वैतसिद्धान्तं प्रचारितवान्, बोधितवान्। भारतस्य चतुर्दिक्षु 4 आम्नायमठान् स्थापितवान्। तस्य 4 शिष्यान् तत्र नियोगितवान्। प्राच्यां पुरीनगरे गोवर्धनमठः, ऋग्वेदे श्रीहस्तामलकाचार्यं नियोगितवान्। दक्षिणायां शृङ्गेरीनगरे शारदापीठं, यजुर्वेदे श्रीसुरेश्वराचार्यं नियोगितवान्। प्रतीच्यां द्वारके कालिकामठं, सामवेदे श्रीपद्मपादाचार्यं नियोगितवान्। उदीच्यां बदर्यां ज्योतिर्मठम्, अथर्वणवेदे श्रीतोटकाचार्यं नियोगितवान्। तदनन्तरं काश्मीरे सर्वज्ञपीठम् आरोहित्वा अन्ते 32 वर्षे केदारं गत्वा तिरोधितवान्। सनातनधर्मस्य पुनഃस्थापनं शङ्कराचार्येण अकरोत् इति। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतं वन्दे भगवन्तो पुनः पुनः। सर्वभ्यो नमस्कारः। मम नाम विष्णुः। इदानीम् अस्माकं परमगुरुवर्याः मनवालमामुनिः विषये किञ्चित् वदामि। मनवालमामुनिः रामानुजाचार्यस्य परम्परायां जातः। मुनिवर्याः तमिलसंस्कृतभाषयोः बहूनि व्याख्यानग्रन्थाः, प्रमाणग्रन्थाः च अनुगृहीतवन्तः। मुमुक्षुपडि व्याख्यानग्रन्थे अष्टाक्षरीमन्त्रविश्लेषणं, द्वयमन्त्रविश्लेषणं, भगवद्गीतायाः चरमश्लोकविश्लेषणं, मुमुक्षुलक्षणम्, आचार्यलक्षणं, शिष्यलक्षणम् इत्यादि विषयान् अद्भुततया विशदीकृतवन्तः। मामुनिवर्यस्य अष्टदिग्गजेषु शिष्येषु प्रतिवादिभयङ्कर अन्नन् इति एकशिष्याः आसन्। ते एव वेङ्कटेश्वरसुप्रभातम् अनुगृहीतवन्तः। रामानुजाचार्याः भगवन्तं प्राप्तुं सर्वाय सुलभमार्गं दत्तवन्तः। मनवालमामुनिवर्याः गुरुप्राप्तिविषये मार्गदर्शनं कृतवन्तः। रामानुजाचार्याः मनवालमामुनिवर्याः प्रतिपादितमार्गे वयम् अपि गच्छामः इति वक्त्वा अहं विरमामि। जयतु भारतं, जयतु संस्कृतम्। एषः विष्णुगुप्तः, चाणक्यः, कौटिल्यः इति तस्य अपरनामानि। कौटिल्यः मगधराज्ये निवसति स्म। कौटिल्यः
तस्य प्रियशिष्यस्य चन्द्रगुप्तमौर्यस्य सहायेन अहङ्कारी मगधाधिपतिं धननन्दं युद्धे पराजितवान्। चन्द्रगुप्तमौर्यः मगधराज्यस्य अधिपतिः अभवत्। कौटिल्यः अर्थशास्त्रः इति प्रसिद्धं ग्रन्थं लिखितवान्। एतस्मिन् ग्रन्थे अर्थशास्त्रं, राजनीतिः, सैन्यव्यवस्थापनं विषयेषु मार्गदर्शनम् अस्ति। कौटिल्यः चाणाक्यनीतिः इति सूत्राणि अपि च रचितवान्। चाणाक्यः नीतेः स्वीकृतसुभाषितानि। यो ध्रुवाणि परित्यज्य अध्रुवं परिषेवते ध्रुवाणि तस्य नश्यन्ति अध्रुवं नष्टमेव हि। त्यजेदेकं कुलस्यार्थे ग्रामस्यार्थे कुलं त्यजेत्, ग्रामं जनपदस्यार्थे आत्मार्थे पृथिवीं त्यजेत्। सुखार्थी वा त्यजेत् विद्यां, विद्यार्थी वा त्यजेत् सुखं, सुखार्थिनः कुतो विद्या, कुतो विद्यार्थिनः सुखम्। धन्यवादः। नमस्ते, मम नाम पारि। अहं चोळराजा अस्मि। एकदा अहं मल्लिकरथां दृष्टवान्। तस्याः आधारः अपि न आसीत्। अहम् उदारमनसा मम रथं लतायाः कृते दत्तवान्। पद्भ्यां राजमन्दिरं प्राप्तवान्। धन्यवादः। सा मीराबाई। मीराबाई अत्युत्तमकृष्णप्रेमी आसीत्। सा राजवंशी आसीत्। सा बाल्यकालतः कृष्णस्य गीतानि गायति स्म। तस्याः विवाहं मेवाड़ राज्यस्य राजा राणा संघेन सह अभवत्। परन्तु सा गिरिधरगोपालः एव तस्याः पति इति मन्यते स्म। सा विविधानि गीतानि, कृष्णभक्तिगीतानि गीतवती स्म। तस्याः एका गीतम्। पायो जी मैंने राम रतन धन पायो, पायो जी मैंने राम रतन धन पायो, पायो जी मैंने राम रतन धन पायो, पायो जी मैंने राम रतन धन पायो। वस्तु अमूलिक धी मेरे सतगुरु, वस्तु अमूलिक दी मेरे सतगुरु, कृपा कर अपनायो, पायो जी मैंने राम रतन धन पायो। मम नाम पद्मिनी। मेवाड़ राज्यस्य अहं राज्ञी। मम पतिः महाराणा रावल रतन सिंहः। चित्तौड़ मेवाड़ राज्यस्य राजधानी आसीत्। राजधान्याः दुर्गम् अभेद्यम्। अतः अल्लाउद्दीन खिल्जी नाम राक्षसपरिवृत्तः षण्मासपर्यन्तं दुर्गम् आवृणोत्। सः दुष्टः मम मुखं द्रष्टुम् ऐच्छत्। मम महावीरः पतिः एतत् कदापि न अङ्गीकृतवान्। खिल्जी मम पतिं कपटेन बन्धीकृतवान्। सेनया सह गत्वा अहं राजानं रक्षितवती। किन्तु तयोः मध्ये प्रवृत्ते युद्धे मम पतिः वीरगतिं प्राप्तवान्। अल्लाउद्दीन जयं प्राप्तवान्। किन्तु सः मां वा राज्यस्य नारीः वा प्राप्तुं न शक्तवान्। 20 सहस्रेण नारीभिः सह जय भवानी उक्त्वा अहं जौहर स्वीकृतवती। एतत् आत्मार्पणं न केवलं शीलरक्षणार्थम् अपि तु धार्मिकाः एतस्य स्मरणात् पुनः मातृभूमिं रक्षेयुः इति। अनेकाः शूराः वीराः तथा एव कृतवन्तः। नो चेत् स्वातन्त्र्यं केवलम् अहिंसया प्राप्यते वा? एषा न केवलं मम कथा, अनेकानां भारतस्य वीराङ्गनानां गाथा। तासां त्यागं मा विस्मरन्तु।
जय भवानी। मम नाम राणा प्रताप सिंह। अहम मेवाड़ राजा श्रीमान महाराणा उदय सिंहस्य पुत्रः। मम माता महारानी जयवंताबाई। अहम सप्ताधिक पंचांगुली उन्नतः। मम शस्त्राणां कवचस्य भारः 8,200 किलो। तावत् भारमहं नीत्वा युद्धान् कृतवान्। अहं मुगल चक्रवर्ती अक्बरस्य आक्रमणं 12 वर्षात् यावत् कृत्वा मम मातृभूमिं संरक्षितवान्। कारणेन अक्बरः भग्नोद्यमः आसीत् यत् सः मां पराजयं कर्तुं न शक्तवान्। मां वशीकर्तुं तस्य राज्ये अर्धभागानि ददातुम् उद्यक्तवान्, परन्तु अहं न अङ्गीकृतवान्। आजीवनं मम मातृभूमिं पराक्रमणात् पराधीनशृङ्खलात् रक्षणार्थं बहवः युद्धान् कृतवान्। मातृभूम्याः स्वतन्त्रतां यावत् न सम्पादयिष्यामि तावतः भूमौ शयनं करिष्यामि। स्वर्णस्थालिकायां भोजनं न करिष्यामि। राजप्रसादेन वासं न करिष्यामि इति अहं भीष्म प्रतिज्ञां कृतवान्। तदा क्रूराणां मुघलराजानां शासने हिन्दुसमाजः आपतः अनुभवति स्म। तदा अहं शिवनेरीदुर्गे जन्मं प्राप्तवान्। अहं शिवाजी महाराजः, मम पिता शाहराजः, माता जिजाबाई। माता मम बालादारभ्य रामायणे महाभारते स्थितानां वीराणां जीवितकथाः श्रावितवती। ताः वीरगाथाः धर्मगाथाः श्रुत्वा मम मनसि अपि स्वयं रामः कृष्णः भीमः भवेम इति भावना जाता। शत्रून् पराजित्य राज्यस्थापनमात्रेण अहं न तृप्तः। प्रजानां सुखसन्तोष्याद्यर्थम् अनेकविधं प्रयत्नम् अहं कृतवान्। सर्वे जनाः विद्यावन्तः भवेयुरिति मम अभिलाषः आसीत्। मम राज्ये पार्सीभाषायाः स्थाने संस्कृतभाषां राजभाषाम् इति घोषयित्वा संस्कृतभाषायाः व्याप्तिं कृतवान्। मम जीवनकाले स्वतन्त्रहिन्दुसाम्राज्यं निर्माय हिन्दुदेशे हिन्दवः सगर्वं यथा निवसेयुः तादृशीं स्थितिं निर्मितवान्। यद्यहं नाभविष्यत् तर्हि भारते सर्वेषां सुन्नतसंस्कारः अभविष्यत् इति तत्कालीनाः भवन्ति स्म। श्री कृष्णदेवरायः 15 शताब्दे अजायत्। तस्य पिता तुलुवनरसनायकः, माता नागाम्बा च अभवत्। सः अतीव धीमन्तः, पण्डितः, वास्तुविदः च आसीत्। सः सनातनधर्मान् आलिङ्ग्य विजयनगरसाम्राज्यं निर्मितवान्। तत्र अनेकदेवालयाः शिलास्थापनम् अपि कृतवान्। श्रीकृष्णदेवरायः आन्ध्रा, ओरिया, रायचूर्, दक्षिणसुल्तान् राज्यानि परिभूत। तस्य राजधानी हम्पीनगरम् आसीत्। तस्य राज्ये अनेक मेधावी मुख्यमन्त्रिणः कवयः आसन्। तेषु श्रीमान् तिम्मरुसु अतिप्रमुखः। विजयनगरसाम्राज्ये अतीव सम्पत्ति, धनं, धान्यं, वज्राः आसन्। श्रीकृष्णदेवरायः तेलुगु, कन्नड, संस्कृतं तथा तमिळुभाषायां पाण्डित्यं कृतवान्। तस्मिन् राज्ये 8 कवयः, साहित्यवर्गे 8 दिग्गजाः इति आसन्। तस्मिन् काले तेलुगुसाहित्यं सुवर्णकालम् आसीत्। श्रीकृष्णदेवराय स्वयम् आमुक्तमाल्यदा महाकाव्यं रचितवान्। सः अनारोग्यकारणवशात् दिवङ्गतवान्। नमस्ते, अहं रानी लक्ष्मीबाई। 1828 वर्षे वाराणसीनगरे मम जन्म अभवत्। मम माता पितरौ मोरोपन्तताम्बे, भगीरथीबाई च आस्ताम्। मम बाल्यनाम मणिकर्णिका। अहं बाल्यकाले शास्त्रविद्यां, शस्त्रविद्यां च प्राप्तवती। झांसी राज्यस्य महाराजा गंगाधर नेवलकरेण सह मम विवाहः अभवत्। तत्पश्चात् मम नाम लक्ष्मीबाई अभवत्। मम पुत्रस्य नाम दामोदरः। मम पत्युः मरणं पश्चात् अहं
झांसी राज्यं शान्तिरूपेण राजितवती। आङ्ग्लेयाः झांसीं परिगृह्णातु इष्टवन्तः, किन्तु अहं मम झांसीं न दास्यामि इति घोषितवती। आङ्ग्लशासनविरुद्धं कर्तुम् अहं शौर्येण सह युद्धं कृतवती। अन्ते ग्वालियरयुद्धे अहं मम शरीरस्य अग्निविशासनं कृतवती। अहं मम जीवनं राष्ट्रसेवायै समर्पितवती। अस्माकं शास्त्रेषु लिखितसन्ति, जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। वन्दे मातरम्। नमस्कारः। अहं देवी अहल्याबाई होल्करः विषये वदामि। सा मराठा मालवक्षेत्रस्य उत्तमा प्रसिद्धा महाराज्ञी आसीत्। सा बहुमुखी प्रतिभासम्पन्ना धर्मपरायणा धीरा न्यायनिष्ठा महिला आसीत्। तस्याः कुशोत्तरबुद्धिः विख्याता। उदाहरणार्थम् एकदा कोऽपि तस्याः समीपे भगवद्गीताम् उक्तवान्। धर्मक्षेत्रे कुरुक्षेत्रे इति प्रारब्धवान्। तदा सा उक्तवती, अग्रे मास्तु, अहम् अवगतवती इति। सः आश्चर्येण पृष्टवान्, किम् अवगतवती देवी इति। तदा सा उक्तवती, क्षेत्रे क्षेत्रे धर्मं कुरु इति एव गीता अस्मान् बोधयति किल इति। एकमेव पङ्क्तिं श्रुत्वा गीतायाः सारम् उक्तवती देवी अहल्या। एतादृशाः चतुराः धीराः उत्तमाः महिलाः भारतदेशे आसन्। जयतु भारतं, जयतु संस्कृतम्। एकतः आङ्ग्लशासनविरुद्धं युद्धं प्रवृत्तम्। अपरतः साहित्यकारैः स्वलेखनीभिः स्वातन्त्र्यसङ्ग्रामः प्रवर्तितः। भारतस्वतन्त्र्यप्राप्तये स्वजीवनम् अर्पितेषु साहित्यकारिषु अन्यतमः कविः, लेखकः, गायकः, सत्याग्राही च आसीत् आन्ध्रप्रदेशतः गरिमल्ल सत्यनारायणवर्यः। आङ्ग्लेयानां दुःशासनम् असहमानः सः मास्तु अस्मभ्यम् आङ्ग्लशासनम् इति उत्कृष्टं गीतं लिखित्वा गायति स्म। सहायनिराकरणोद्यमकाले आन्ध्रप्रदेशे शतशः देशभक्ताः गान्धिवर्यवत् वेषधारणं कृत्वा त्रिवर्णध्वजान् गृहीत्वा च मार्गेषु गच्छन्तः इदं गीतं गायन्ति स्म। एवं देशभक्तिगीतैः लेखैः च जनजागरणं कुर्वता तेन स्वातन्त्र्यान्दोलनस्य प्रोत्साहनं कृतम्। सत्यनारायणवर्यस्य रचनैः भीताः आङ्ग्लाधिकारिणः तं बहुवारं कारागारवासाय प्रेषितवन्तः, किन्तु सः स्वदेशं भारतं पराधीनतायाः मोचयितुं स्वलेखनीमेव खड्गं कृत्वा स्वातन्त्र्यान्दोलने भागस्वामी जातः। तस्मात् सामान्यजनाः, देशभक्ताः, स्वातन्त्र्यसमरवीराः च सत्यनारायणवर्यस्य रचनैः प्रेरिताः। एतादृशं देशभक्तं स्मरन्तः वयं धन्याः। मम नाम सुब्रह्मण्य भारती। मम जन्म एट्टयापुरम नगरे तमिळुनाडुराष्ट्रे तमसवर्षे 1882 डिसेम्बर् मासे 11 दिने अभवत्। माता लक्ष्मीः, पिता चिन्नस्वामी अय्यरः। वाराणसी नगरे मम वेदाध्ययनं कृतवान्।
सिक्खजनैः प्रेरिताहं शिरस्त्राणधारणं प्रारब्धवान्। स्वदेशमित्रान् नाम्नी पत्रिकायाम् अहम् उपसम्पादकरूपेण कार्यं कृतवान्। तत्र अनेक देशभक्तिपूरितलेखान् प्रकाशयति स्म। महिलानां समानत्व आन्दोलनार्थम् अपि लेखितवान्। युवजनान् स्वतन्त्रता संग्रामार्थ प्रेरयति स्म। आङ्ग्लेयराज्यस्य उपद्रवात् अहं पाण्डिचेरी नगरं गतवान्। तत्र पत्रद्वयम् इण्डिया विजय च प्रकाशितवान्। अहं द्राविडभाषायां पाञ्चाली शपथम् इति देशभक्तिपूर्णपुस्तकं रचितवान्। मया पतञ्जलि योगसूत्राः भगवद्गीता च द्रविडभाषायाम् अनुवादितः अपि। वन्दे मातरम्। नमः सर्वेभ्यः। केऽपि जानन्ति वा मां? जनाः मां भारतस्य लोहपुरुषः इत्यपि वदन्ति। मम जन्मदिनम् एकतादिवसरूपेण आचरन्ति अपि। मम नाम सर्दार् वल्लभाई पटेलः। मम जन्म भारतदेशे गुजरातराष्ट्रे नदियादनगरे 1875 तमस्य वर्षस्य अक्टोबर् मासस्य 31तमे दिनाङ्के अभूत्। मम माता लाडबाई, मम पिता झवेरभाई कृषकः आसीत्। मातापितरौ कथाकथनेन बाल्ये एव मम मनसि साहसनिर्भयताबीजान् स्थापितवन्तौ। भारतदेशे डिस्ट्रिक्ट् लीडर् परीक्षायाम् उत्तीर्णः अहम् इंग्लैण्ड् देशे बारिस्टर् पदवीं प्राप्तवान्। गान्धी महात्मना प्रभावितः अहं भारतस्वतन्त्रतासङ्ग्रामे बहुषु सत्याग्रहेषु भागमूढवान्। यदा भारतदेशः स्वतन्त्रतामवाप्तवान् तदा अहं भारतस्य उपप्रधानमन्त्री गृहमन्त्री च नियुक्तः अभवम्। भारतदेशे इतस्ततः प्रकीर्णानि बहूनि लघूनि राज्यानि मया विलीनानि कृतानि। राज्यानाम् एकीकरणेन भारतस्य स्वतन्त्रतां स्थिरीकृतवान् अहम्। ततः आरभ्य भारतस्य लोहपुरुषः नाम्ना प्रसिद्धः अभवम् अहम्। नमः सर्वेभ्यः। जयतु संस्कृतं, जयतु भारतम्। नमस्कारः। मम नाम मोक्षगुण्डं विश्वेश्वराय, किन्तु सर्वे जनाः मां सर् MV इति आह्वयन्ति। मम जन्मदिनः 15 सेप्टेम्बर् आसीत्। भवन्तः जानाति किं? तस्मिन् दिने भारतीयाः इंजिनियर्स् डे इति आचरन्ति। मम लघु परिचयं शृणोतु। अहं मुद्देनहळ्ळि ग्रामे मैसूरु राज्ये जन्म प्राप्तवान्। मम मातापितरौ मोक्षगुण्डं श्रीनिवासशास्त्री वेङ्कटलक्ष्मम्म आस्ताम्। मम पिता संस्कृतपण्डितः आसीत्। अहं BSc डिग्री मद्रास् विश्वविद्यालयतः प्राप्तवान्। पूना महाविद्यालयतः डिप्लोमा इन् सिविल् इंजिनियरिंग् प्राप्तवान्। अहं बहूनि अभ्यन्तरणकार्याणि इत्यर्थे सिविल् इंजिनियर्स् प्रोजेक्ट्स् कृतवान्। भारतीय शासनं माम् उच्चशिक्षणाय ब्रिटन् प्रेषितम्। अहं टु प्रोटेक्ट् द विशाखपट्टनम पोर्ट् फ्रम् सी एरोजन् एकं व्यवस्थां कृतवान्। अहं हैदराबाद् नगरस्य कृते फ्लड् प्रोटेक्शन् सिस्टम् व्यवस्थामपि निर्मितम्। I also patented a system of automatic rear floodgates for many dams. मैसूरु राज्यं मां चीफ् इंजिनियर् नियुक्तवान्। अनन्तरं राज्यस्य दिवान् अपि नियुक्तवान्। अहं मैसूरु राज्यस्य कावेरी नद्याः उपरि निर्मितं कृष्णराजसागरः इति नाम्नि जबन्दस्य मुख्यतन्त्रज्ञः आसम्। अहं बेङ्गलूरु नगरे गवर्नमेंट इंजिनियरिंग कॉलेज स्थापनाय साहाय्यं कृतवान्। एतेषाम् आर्जनानां प्राप्तिः कारणेन
माम् आधुनिकमैसूरु राज्यस्य जनकः फादर् आफ् मॉडर्न् मैसूर् इति आह्वयन्ति। ब्रिटिश् सर्कारः मां नैट्हुड् पुरस्कारः दत्तवन्तः। भारतीयसर्कारः मह्यं भारतरत्नः पुरस्कारः प्रणीतवन्तः। धन्यवादः। सा सरोजिनी नायडू। तस्याः जननं हैदराबाद् नगरे 1879 फेब्रुवरी मासस्य 13 दिनाङ्के अभवत्। सा बहुमेधावी। सा 12 वर्षे एव मेट्रिकुलेशन् कृतवती। तत्कालस्य निजां राज्यतः पारितोषिकं नीत्वा पठनार्थं लण्डन् नगरं गतवती। अनन्तरं भारतम् आगत्य नेशनल् काङ्ग्रेस् मध्ये मुख्यकार्यकर्त्री अभवत्। भवन्तः जानन्ति वा, सा भारतदेशस्य प्रथममहिळा गवर्नर् अस्ति। 1947 तः 1949 पर्यन्तं युनैटेड् प्रोविन्सेस् प्रान्तस्य गवर्नर् अभवत्। सा अत्युत्तम आङ्ग्लभाषा कवयित्री अपि आसीत्। सा नैटिङ्गेल् आफ् इण्डिया मान्यता स्वीकृतवती। I think, yeah, this is very, yeah, I did not expect it would be like this. Yeah, to all the teachers, whoever, to all, everyone who has contributed to this beautiful presentation, thank you from the bottom of my heart. And yeah, this is really a great presentation. Adbhutaha. Agre Saramaha. I think, yeah, next Mahodaya, Krishna Mahodaya, Bhavan, धन्यवाद समर्पणं करोति वा? अनन्तरं शान्ति मन्त्रमपि वदतु महोदय। आं महोदय। निधिसमर्पणम् अस्ति वा महोदय? निधिसमर्पणं विषये अपि वदति वा? अधुना तत् न महोदय। निधिसमर्पणं तत् अभवत् किल? Thank you everyone for joining our Bharati Puja program. And first of all, I would like to thank all the elders who graced the occasion to bless the Samskrita Bharati community. Thanks to Saraswati Mahodaya, our Sanchalika, for joining us and explaining the three Bharatis that we are worshipping as part of Bharati Puja. Thank you, Mahodaya. It's enlightening for us. I would like to thank all the teachers who came together in a very short time and presented came up with the videos and about the great people of India. And lastly, I would like to thank Raghuraman Mohodaya to stitch all this together at till the last minute and making the presentation a very beautiful one and very for inspiring one. Thank you everyone for joining, and there is one Mukhya Suchana. So after this program is over, all the students are supposed to go to their corresponding Zoom classes. So the classes will continue after this program. Okay. Shanti mantra muktva viramamaha. Sarve bhavantu sukhinah. Sarve santu niramayaha. Sarve bhadrani pashyantu. Ma kaschit dukkha bhag bhavet.
ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। श्रीगुरुभ्यो नमः। हरिः ॐ। अस्तु, धन्यवादः। धन्यवादः। धन्यवादः पुनर्मिलामः। धन्यवादः।